अंकित उपनीयतु यः शिष्यम् इत्यादि स्मरणात् तदनुसारेण अष्टवर्षादि श्रुत्यात्मने पदबलाद् उपनयने प्रतीयमानस्य आचार्यकहेतुत्वस्य तन्निर्वर्त्य अध्यापनद्वारा द्वारकल्पना औचित्यात् तदाचार्यकं यद्यपि यद्यपि आधान निष्पाद्य आधान निष्पाद्यम आहवनीयत्वादि इत्यादिकम् आहवनीयत्वादिकम् इव अलौकिकातिशयरूपं न स्वतः स्वतः पुरुष पुरुषार्थः तथापि आचार्याय दक्षिणां दद्यात् देया इत्यादि स्मरणात् दक्षिणादानादि हेतुत्वेन गौणपुरुषार्थो भवति इति अतः तत्कामो अध्यापनविदो नियुज्य इति सनियुज्यकेन तेन विधिना अध्यापनं तावत् प्रयुज्यते। लौकिकेन अपि अध्ययनेन निर्वहति। लौकिकेन तत्र केवलार्थमात्रम् अधीत्य लौकिकेन अध्ययने अपि निर्वाहः भवति। तथापि उपनयनद्वारा विहितस्य एव अध्ययनस्य तेन प्रयुक्तिः। कथम्? उपनयनं तावद् अध्यापनाङ्गम्। उपनीयतु यः शिष्यम् इति स्मृतौ उपनयनाध्यापनयोः समानकर्तृकत्वप्रतिपादनात् अष्टवर्षं ब्राह्मणम् उपनयीत तमध्यापयीत इति श्रुतौ। तत्शब्दपरामृष्टोपनीतस्याध्यापनम् अनन्वयागमात् उपनीय इति आत्मनेपदश्रुत्याध्यापन अध्यापनस्य आचार्यकस्य उपनयनफलत्वप्रतिपादनात् च उपनीयते उपनीय उपनयनस्य च उपनेयासक्तिः प्रयोजनं दृश्यत इति तद्वारेण तदङ्गम्। स्पष्टम्? अग्रे पठ्यताम्। जी स्वामी चरणम्। उपनेयस्य उपनय उपनेयस्य उपनयनस्य उपनयनस्य च उपनेयाशक्तिः प्रयोजनं दृश्यते इति तद्वारेणैव तदङ्गम्। दृष्टद्वारे संभवत्यदृष्टद्वारकल्पना योगात् न च अध्यापनं प्रत्यनुपयोगिन उपनेयस्यासक्ति अध्यापनोपकारिणी इत्युपनेयस्य अध्यापनापेक्षित व्यापारकांक्षायाम् उपनयनं प्रक्रम्य विधीयमानम् अध्ययनं तद्व्यापारतया कल्प्यत इति तत्रोपनयनद्वारा विहित अध्ययनस्याध्यापनविधिना प्रयुक्तिः इति। एतद् विघटनाय विघट विघट एतद् विघटनायोपनयनम् अध्ययनस्याङ्गं नाध्यापनस्य इति दर्शयितुम् आद्यविशेषणम्। पुनः पठ्यताम्। एतद् विघटनायोपनयनम् अध्ययनस्याङ्गं नाध्यापनस्य इति दर्शयितुम् आद्यविशेषणम्। उपनयनम् अध्यापनस्य अङ्गम् उपनयनं न भवति, अध्ययनस्य अङ्गं भवति। हाँ अध्ययनस्य अङ्गं भवति नाध्यापनस्य इति दर्शयितुम् आद्यविशेषणम्। ये कर्तृवाच्ये वर्तते। अष्टवर्षं ब्राह्मणम् उपनयीत तमध्यापयीत। जी स्वामी। अग्रे अग्रे पठामि स्वामी। उपनयनम् उपनेय ब्राह्मणाद्यर्थम् वतन्ते ब्राह्मणम् उपनयित ग्रीष्मे राजन्यं सरदि वैश्यम् इति द्वितीया श्रुतिभिः तथावगमात्। तादर्थश्च तस्य तदीयकार्याध्ययनाङ्गत्वेन तदुपयुक्तत्वे निर्वहति न तु अन्यदीयकार्याध्यापन अङ्गत्वेन उपयुक्तत्व इति। आचार्यकं जातं तदनुसारेण
अष्टवर्षादि श्रुतौ आत्मनेपदबलात् उपनयने प्रदीयमानस्य आचार्यक हेतुत्वस्य तन्निरवर्त्या अध्यापनद्वार कल्पनौचित्यात्। तदाचार्यकं यद्यपि आधान निष्पात्यम आवाहनीयत्वादिकम् इव अलौकिकातिशय रूपम न स्वतः पुरुषार्थः, तथापि आचार्याय दक्षिणां देय इति अधीतम् अष्टवर्षं ब्राह्मणम् उपनयीत तमध्यापयीत इति श्रुतौ तशब्दपरामृष्टोपनीतस्य अध्यापना अन्यया अवगमात् उपनीय इति आत्मनेपदश्रुत्या अध्यापनफलस्य आचार्यकस्य उपनयनफलत्वप्रतिपादनात् च उपनयनस्य चोपनेया आसक्तिः प्रयोजनं दृश्यत इति तद्वारेणैव तदङ्गम्। दृष्टद्वारे संभवति यदृष्टद्वार कल्पना योगात्। तत्र दृष्टद्वारेण एतत् संभवति, अदृष्टद्वारेण तत्र कल्पनायाः योग्यत्वम् अयोगात्। अजाध्यापनं प्रति अनुपयोगिनम् उपनेयस्य आसक्ति अध्यापनोपकारिणी इति उपनेयस्य अध्यापनापेक्षित व्यापारकांगायाम् उपनयनं प्रक्रम्य विधीयमानमध्ययनं तद्व्यापारतया कल्प्यत इति तत्रोपनयनद्वारा विहिताध्ययनस्य अध्यापन विधिना प्रयुक्तिः इति। अध्यापनं प्रति अनुपयोगिनम् उपनेयस्य आसक्तिः, तत्र उपनेयस्य अध्यापने उपनेयस्य आसक्तिः न भवति। केवलं ब्रह्मविचारे ब्रह्मज्ञाने भृगुरः वै वारुणे पितरम् उपससार अधीहि भगवो ब्रह्मेति अत्र अध्येतुः आसक्तिः अपेक्षते, किन्तु उपनेयस्य आसक्तिः अध्ययनोपकारिणी इति उपनेयस्य अध्यापनापेक्षित व्यापारकावायाम् उपनयनं प्रक्रम्य विधीयमानम् अध्ययनं तद्व्यापारतया कल्प्यत इति तत्र उपनयनद्वारा अध्ययनस्य अध्यापन विधिना प्रयुक्तिः। विघटनाय उपनयनम् अध्ययनस्य अंगं न अध्यापनस्य इति दर्शयितुम् आद्यविशेषणः तत्र उपनेय माणवकस्य नानेन कश्चित् अनुपनीताः यथा कथञ्चित् वेदानधीत्य अध्याप्य तत्र उपनीय माणवान् अध्यापने अधिक्रियते। कथम् किं स्वामिनः? जी स्वामिनः। नाध्यापनस्य इति उपनयनम् अध्यापनस्य किम् अंगं नास्ति जी स्वामिनः इति दर्शयितुम् आद्यविशेषणम् उपनयनम् उपनेय्य ब्राह्मणात् अर्थम्। तत् चतुर्णां वर्णानाम् उपनयनम् अत्र विधीयते। वसन्ते ब्राह्मणम् उपनयीत, ग्रीष्मे राजन्यं, शरदि वैश्यम् इति द्वितीया श्रुतिभिस्तथावगमात्। तादर्थ्यं च तस्य तदीयकार्याध्ययनाङ्गत्वेन तदुपयुक्तत्वे निर्वहन्ति, न तु अन्यदीय कार्याध्ययनाङ्गत्वेन कार्याध्यापनाङ्गत्वेन अन्योपयुक्तत्व इति। तत्र युक्तिं सूचयितुं ब्राह्मणादि उपयुक्ते इति उपनयन विशेषणम्। यद्यपि यागेन स्वर्गं भावयेत् इत्यादि द्वितीया श्रुति अवगतं निरवर्त्य कर्मत्वं कार्यान्तराङ्गत्वं विनापि संभवति। यद्यपि यागेन स्वर्गं भावयेत् इत्यादि द्वितीया श्रुति अवगतं निरवर्त्य कर्मकत्वं कार्यान्तराङ्गत्वं विनापि संभवति, तथापि संस्कार रूप क्रियायाः कर्मार्थत्वं कार्यान्तराङ्गत्वेनैव निर्वाह्य। स्पष्टम्? जी स्वामिनः। भूतभाव्य उपयोगं हि द्रव्यं संस्कारमर्हति इति न्यायात्। किं भवति तन्न्यायः स्वामिनः?
भूतभाग्यद्रव्यं हि संस्कारमपेक्षति तत्र भाविद्रव्यस्य संस्कारः भवति। भाविद्रव्यस्य भावी भवति आप्यः पयः संस्कार्य उलूखलः प्रोक्षणादिभिः। भाविद्रव्यः संस्कारभूतभव्य भाविद्रव्यः संस्कारमर्हति। दोषापनयन गुणाधानम् एतेषामेव भवति। येषु पूर्वमेव संस्कृतेषु संस्कारापेक्षा नास्ति और यह यत्र गुणाधान संस्कारादीनि न सम्भवन्ति तत्रापि संस्कारापेक्षा नास्ति। भूतभव्य भव्य नास्ति भावी द्रव्यमेव हि संस्कारम् अर्हति। किं लिखितम्? जी तदेव भूतभाव्युपयोगं हि द्रव्यं संस्कारम् अर्हति इति न्यायः। भूतभावी उपयोगं हि द्रव्यम् उपयोगं हि द्रव्यं संस्कारम् अर्हति। यद् संस्कृतम् उलूखलादिभिः प्रोक्षणादिभिः संस्कृतः उलूखलः भावी कर्मणि उपयुज्यते। एवम् एकदं रामचन्द्रमहाभागाः सन्ति किम्? सन्ति स्वामिनः। एवमेव आचार्य यदि भूतभावी उपयोगं हि द्रव्यम् उपयोगं हि द्रव्यं संस्कारमर्हति। उपयोगम् उपयोग्यं वा उपयोगी वा उपयोगं हि लिखितं स्वामिनः। तथापि संस्काररूपक्रियायाः कर्मार्थत्वं कार्यान्तराङ्गत्वेनैव निर्वाह्यम्। भूतभाव्युपयोगं हि द्रव्यं संस्कारम् अर्हति इति न्यायः। पृष्ठसङ्ख्या पृष्ठसङ्ख्या स्वामिचरणाः वर्तते 24। यद्यपि यागेन स्वर्गं भावेत् इत्यादि द्वितीया श्रुत्यावगतं निर्वर्त्य कर्मत्वं कार्यान्तराङ्गत्वं विनापि सम्भवति, तथापि संस्काररूपक्रियायाः कर्मार्थत्वं अच्छा अत्र आगतः। ततश्च ये न्यायः भूतभावी उपयोगं हि द्रव्यं संस्कारमर्हति। भूतद्रव्यं भावी द्रव्यम् एव संस्कारमर्हति। उपयोगम् इति स्थाने उपयोगे इति पाठः समीचीनं प्रतीयते। यतोहि अग्रे वक्ष्यति भूतोपयोगाभावात् भावी उपयोगे वक्तव्ये। तो एवं यदि पाठः स्यात् भूत भावी उपयोगे हि द्रव्यं संस्कारमर्हति, न हि संस्कारः संस्कारैकप्रयोजनं भवति। कथम्? जी संस्कार्यः उलूखलः प्रोक्षणादिभिः उलूखलः संस्कृतः उलूखलः अग्रे भावी अभिश्रवणादौ प्रयुज्यते। जी वक्तव्ये तस्य अध्यापनाङ्गत्ववादिनी अध्ययनं कुर्वन् माणवकः तद्वारा तस्य अङ्गं भवति इति वक्तव्यत्वात् उपनयने पूर्ववृत्ते सति प्रथमोपनिपतितम् उपनेयगतत्वेन अन्तरङ्गं च अध्ययनं प्रत्येव अङ्गत्वं युक्तं न तु अध्यापनं प्रति इति शङ्कान्तर्निराकरणं तत्पूर्वकं युक्त्यन्तरं च सूचयितुम् उपनयनाङ्गकस्य इति अनुक्त उपनयन संस्कार पूर्वकस्य इति उक्तम्। तत्र उपनयन संस्कृतस्य भूतोपयोगाभावात् उपनयन संस्कृतस्य माणवकस्य भूतोपयोगः नास्ति किमपि। उपनयनात् पूर्वं तस्य न भवति किमपि संध्याम् उपासीत् इत्यादिकं। भूतोपयोगाभावात् भावी उपयोगे वक्तव्ये तस्य अध्यापनाङ्गत्ववादिनामपि अध्ययनं कस्य उपनयनस्य अध्यापनाङ्गत्ववादिनापि ये उपनयनस्य अध्यापनाङ्गत्वम् अपि भवति इति वादिनां मते अध्ययनं कुर्वन् माणकः तद्वारा तस्य अङ्गं भविष्यति इति वक्तव्यात् वक्तव्यत्वात् उपनयने पूर्वप्रवृत्ते सति
प्रथमोपनिपतितम उपनिपतितम उपनेयगतत्वेन अंतरंगम चाध्ययनम प्रति एव अंगत्वम युक्तम न तु अध्यापनम प्रति इति शंका अंतर्निराकरण पूर्व तत्र उपनयनस्य अध्ययनम प्रति एव अंगत्वम न तु अध्यापनम प्रति शंकांतर्निराकरणम तत्पूर्वकं युक्त्यंतरं च सूचयितुम् उपनयनांगतस्य इति उक्त्वा उपनयन संस्कार पूर्वकस्य इति उक्तम् अनेन उपनयनाध्ययना अध्ययनयोः आमनान पौर्वापर्यमत्र विवक्षितम् उपनयनं तदनन्तरम् अध्ययनम् अत्र अग्रे सन्ध्यादिमन्त्राणां तत्र प्रसङ्गः आगमिष्यति वेदानां भात् जी उपनेयगतत्वेन अंतरंगम चाध्ययनम प्रत्येव अंगत्वं युक्तं न स्वाध्याय न तु अध्यापनं प्रति इति शंकान्तरनिराकरणं तत्पूर्वकं युक्त्यन्तरं च सूचयितुम् उपनयन अंगकस्य इति अनुक्त्वा उपनयन संस्कार पूर्वकस्य इति उक्तम् उपनयन संस्कार पूर्वकस्य एव किम् अध्येयत्वम् अध्ययनम् अनेन उपनयनाध्ययनयोः आम्नानपौर्वापर्यमत्र विवक्षितं स्वाध्यायोऽध्येतव्यः इति उत्तरवाक्य गर्गजी आगत स्वाध्यायोऽध्येतव्यः इति उत्तरवाक्यात् अन्वयिनो अध्ययनविधिग्रहणस्य काकाक्षिन्यायेन पूर्ववाक्येऽपि अन्वयात् तत्र स्वाध्यायोऽध्येतव्यः अत्र अध्येतव्यः अत्र अध्यापितव्यः इत्यस्मिन् उपनयनसंस्कृतस्य भूतोपयोगा अनेन को वर्तते स्वाध्यायोऽध्येतव्यः उपनीय तस्य अध्ययनांगत्वं सूच्यते तस्य वाक्येन विरोधाभावात् ये स्वाध्यायोऽध्येतव्यः इति उत्तरवाक्य अन्वयिनो अध्ययनविधिग्रहणस्य अध्ययनविधि उपनीय तमध्यापयेत् तत्र अध्येतव्यः वाक्यान्ययिनो अध्ययनविधिग्रहणस्य काकाक्षिन्यायेन पूर्ववाक्ये अपि अन्वयात् काकाक्षिन्यायः किं भवति यथा काकः एकेनैव चक्षुषा उभयत्र पश्यति मणिजी सन्ति किम् ओ शिवं त्रिपाठी जी अस्मि स्वामीचरणः अत्रैव अस्मि काकाक्षिन्यायः ज्ञायते यथा काकः एकेनैव चक्षुषा पश्यति उभयत्र पश्यति तद्वत् पूर्ववाक्येऽपि अन्वयात् पूर्ववाक्यं किमासीत् उपनयने पूर्ववृत्ते सति प्रथमोपनिपतितम् उपनेयगतत्वेन अंतरंगम चाध्ययनं प्रति एव अंगम् जी उपनयनस्य अध्ययनं प्रति अंगत्वं युक्तं न तु अध्यापनं प्रति किन्तु अस्मिन् वाक्ये स्वाध्यायोऽध्येतव्यः तत्र उपनयनस्य स्वाध्यायेऽपि और अध्ययनेऽपि अंगत्वं सूच्यते काकाक्षिन्यायेन तथा च उपनयस्य द्वितीया श्रुत्या उपनेयार्थत्वे प्रतीते किमर्थम् अहम् उपनयन संस्कारेण आचार्य समीपं प्रापिता इति कार्याकांक्षया उपनयन विध्यनन्तरम् अकर्तृकतया विहितस्य अध्ययनस्य कर्त्राकांक्षया च उपनयाध्ययनयोर् एकवाक्यता भवति उपनयनम् और अध्यापनं तमध्यापयीत एकस्मिन् वाक्ये वर्तते तम जनिंग आज आप तम
तमध्यापयीत अध्यापयीत उपनीय तमध्यापयीत एकस्येव विहितस्य अध्ययनस्य कर्त्राकांक्षया च उपनयन अध्ययनयोः एकवाक्यता भवति वाक्यप्रमाणेनापि तस्या अध्ययनाङ्गत्वम् इति तेन सूच्यते। अध्ययनाङ्गत्वम् अत्र शङ्का उदेति ननु च उपनीत इति आत्मनेपदं श्रुतिवाक्यप्रमाणात् बलवत् इति चेत् न तस्याः वाक्येन विरोधाभावात् उपनीय आचार्यः गर्भादष्टमे वर्षे माणवकम् उपनीय तमध्यापयीत। तो अत्र तेषां व्यावर्तनम् अपि शक्यते। यतोहि अध्यापने उपनीय अध्ययने त्रैवर्णिकानाम् अधिकारः रोगनम् किन्तु उस्मीय अध्यापने तो केवलं ब्राह्मणानामेव पूर्वकम् अध्यापने केवलं ब्राह्मणानाम् अधिकारः। सत्यं। तो अतएव उपनीय इति आत्मनेपदश्रुतिवाक्यप्रमाणात् बलवती इति चेत् न तस्याः वाक्येन विरोधाभावात् तथा हि आचार्यक हेतुत्व विषय वैशिष्ट्यं समीपप्रापणरूपे धात्वर्थेन प्रत्यायते न तु आहत्य आहत्य अग्रे किमस्ति आहत्य धात्वर्थस्य अध्यापनाङ्गत्वं बोध्यते। आचार्यक हेतुत्व वैशिष्ट्यं कस्य अध्यापनस्य जी समझ समीप प्रापण रूपम प्रापणम अपि कर्तृवाच्यं वर्तते। उपनयनं नाम पितॄणां माणवकस्य आचार्य समीपे यत् प्रापणं भवति तस्य नाम भवति उपनयनम्। अत्र अतीव शोभनं अत्र लिखितं किमर्थम् अहमत्र प्रापितः माणवकद्वारा। अच्छा जाते तो जातम् सम्मानन उत्संजन आचार्य कर्ण तस्य वाक्येन विरोधाभावात्। जी कर्ण ज्ञान भृति विगणन अव्यय न अत्र शंका भवति जी समझना। ननु च उपनीय इति आत्मनेपदश्रुतिः वाक्यप्रमाण प्रमाण प्रमाणात् बलवती इति चेत् न उपनीय तस्याः वाक्येन विरोधाभावात् तथा हि आचार्य हेतुत्व वैशिष्ट्यं समीप प्रापण रूपेण धात्वर्थेन प्रत्याय्यते। एक वाक्यं वर्तते उपनीतेनोपनय्यामि उपनीतेन उपनय्यामि। ये प्रायशः यज्ञोपवीत धारण मंत्रे ये ब्राह्मणारण्य के शताध्वानीय ब्राह्मणे वाक्यम अधिकं वर्तते। यज्ञोपवीतं बलमस्तु तेजः यज्ञोपवीतमसि यज्ञस्य तोपनीतेनोपनय्यामि तस्या वाक्येन विरोधाभावात् तथा हि आचार्य हेतुत्व वैशिष्ट्यं समीप प्रापण रूपेण धात्वर्थेन प्रत्याय्यते न तो अग्रे किमस्ति धात्वर्थस्य अध्यापनाङ्गत्वं बोध्यते। बोध्य सम्मानन उत्संजन आचार्यकरण ज्ञानभूति विगणनम विगणन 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 अप्ययेषु नियः इति आचार्यकरणा विशिष्टे धात्वरते नयते आत्मनेपद विधानात्। अस्मिन् सूत्रे सम्मानन उत्संग आचार्यकरण ज्ञानभृति विगणन अव्ययेषु नियः। तो नियः इति प्रत्यये कृते सति कस्मिन् उपपूर्वकम् किं भवति आत्मनेपद विधानात् तत्त्वाचार्य हेतुकं साक्षात् उपनयनस्य न संभवति। तत्तु आचार्य उपनयनस्य साक्षात् न भवति पितृणा आचार्यस्य समीपे माणवकः नीयते। उपनीयतु यः शिष्यं वेदमध्यापयेत् द्विजः
संकल्पम सरहस्यम च सकल्पम सकल्पम सरहस्यम च तमाचार्यम प्रचक्षति। तो अत्र उपनयनम समीप प्रापणम तद्भवति पितृणा तत्पितृणा क्रियते। श्रवणम जी स्वामिचरण। शिष्यं वेदमध्यापये द्विजाः सकल्पं सरहस्यं च तमाचार्यं प्रचक्षते। आचार्यः कः? आचार्यकरण विशिष्टे धात्वर्थे नयतेरात्मपद विधानात्। साक्षादुपनयनस्य न संभवति। उपनयतु यः शिष्यं तत्र तत्तु आचार्य हेतुत्वं उपनयनस्य न संभवति। आचार्यः क्व नेष्यति माणवकम्। उपनीयतु यः शिष्यं वेदमध्यापयेत् द्विजः सकल्पं सरहस्यं च तमाचार्यं प्रचक्षति इति तस्य उपनयन पूर्वक अध्यापन फलत्वस्मरणात्। किन्तु अध्यापन निरवर्तन द्वारा इति अनया प्रणालिकया तस्याध्यापनांगत्वं प्रत्याय्यत इति उपपादनीयम्। एवं च द्वार विचारे तस्याध्ययनांगत्वेन सिद्ध्यति। अध्यापनांगत्वं प्रत्याय्यत इति उपपादनीयम्। एवं च द्वार विचारः किम्? निर्वर्तनद्वारेण निर्वर्तनद्वार विचारे तस्य अध्ययनांगत्वमेव सिद्ध्यति। कथम्? उपनयनस्य अध्यापन निवर्तकत्वम् अपि न साक्षात्। उपनयनस्य अध्यापन निर्वर्तकत्वम् अपि न साक्षात्। किन्तु उपनयनेन विना नोपनयेत् न उनोपनेयस्य आचार्य समीप प्राप्तिः। तां विना नाध्ययनम्। उपनयनेन विना नोपनेयस्य आचार्य समीप प्राप्तिः अत्र पौर्वापर्यं किमपि विचारणीयम्। शर्ममहाभाग, उपनयनेन विना उपनेयस्य आचार्य समीप प्राप्तिर्न भवति। तां विना अध्ययनं विना अध्यापनम् इति तदपि परंपरया उपपादनीयम्। तो एवं परंपरया किं प्राप्यते? आदौ उपनेयस्य आचार्य समीप प्राप्तिः, तदनन्तरम् उपनयनम्। अत्र ये व्युत्क्रमः कथं समाधातुं शक्यः? अत्र वस्तुतः उपनयनं तु तत्र तादृशे क्रियया माणवकस्य संस्कारकरणमेव उपनयनमस्ति। तर्हि समीपगमनानन्तरं तादृशक्रियाविशेषेण तादृशसंस्कारद्वारा अध्यापनविधिः तदनन्तरम् अध्यापनविधिः इत्यपि परम्परया सेत्स्यति। तो उपनयनेन बिना उपनेयस्य आचार्य समीप प्राप्तिः नहीं, और उपनेयस्य आचार्य समीप प्राप्तिं विना अध्ययनं न भवति। अध्ययने असति अध्यापनं न भवति। तदपि परंपरया उपपादनीयम्। एवं च अस्यां परंपरायाम् अध्ययनस्य प्रथमनिविष्टत्वात् एकस्मिन् लघुक्षरीयसूत्रे वेदाध्यायी स्वतः वेदाध्यायी अन्यान् उपनयित एवं आचार्यस्य शुचिराचार्य उच्यते। दयालु वेदपाठिश्च दयालु वेदाध्यायी शुचिराचार्य उच्यते। आचार्यस्त्वत्र उपनेता आचार्य विषयम् इति लघुक्षरीय सूत्रकारः। प्रभाकरेण अपि तत् आचार्यकरणमेव विधिः स्वीकृतं। यथा आचार्ये विचार्यते तर्हि आचार्यकरणमेव प्राधान्येन तत्र स्वाध्यायो अध्येतव्यः आचार्यकरणं तम् अध्यापयित इत्यनेन क्रियते। तां विना नाध्ययनो च। एवं च अस्या परंपरायाम् अध्ययनस्य प्रथम निविष्टत्वात् उपनेयगतत्वेन अंतरंगत्वात् उपनेय संस्कारत्व प्रतिपादक द्वितीया श्रुति अनुग्रहात् उपनेयगतत्वेन अंतरंगत्वात् उपनेय संस्कारत्व प्रतिपादक द्वितीया श्रुतिः
द्वितीया श्रुतिः तमध्यापयीत। प्रथमा श्रुतिः भवति प्रथमा श्रुतिः अष्टवर्षं ब्राह्मणम् उपनयीत। द्वितीया श्रुतिः तमध्यापयीत। उपनयनं विद्यार्थस्य श्रुतितः संस्कारः। उपनयनं विद्यार्थस्य श्रुतितः संस्कारः। ये आपस्तम्भधर्मसूत्रम् उदाहरितम् अत्र। इति स्मृत्यनुग्रहात् च तस्य अध्ययनाङ्गत्वमेव सिद्ध्यति। अध्ययनाङ्गत्वेपि तस्य अग्न्यङ्गत्वेपि आधानस्य कृतफलोपकारकत्ववत् अध्यापनफलोपकारकत्वस्य उपपत्त्या आत्मनेपदश्रुतेः तदबलम्बन उपपत्तेः किञ्च आत्मनेपदश्रुत्यैव अध्ययनाङ्गत्वम् उपनयनस्य सिद्ध्यति। अध्ययनाङ्गत्वमेव सिद्ध्यति स्मृत्यनुग्रहात्। तो विद्यार्थः यह विद्यार्थम अर्थात अध्येतुः यदि स्मृत्यनुग्रहात् तस्य अध्ययनाङ्गत्वमेव सिद्ध्यति। अध्ययनाङ्गत्वेपि तस्य अङ्गत्वे अग्न्यङ्गत्वेपि आधानस्य कृतफलोपकारकत्वात्। ये निरग्निकानाम् उपनयनं भवति तत् किम् अध्ययनाङ्गत्वं न भवति। मया बहवः अवलोकिताः, तेषां निरग्निकानाम् उपनयने अग्न्याधानं नैव भवति। ये सामवेदीयानां सामवेदीयेषु बहवः निरग्निकाः अपि सन्ति, तेषाम् उपनयने एवं न भवति। अत्र अग्नि अध्ययनाङ्गत्वेपि तस्य अग्न्यङ्गत्वेपि आधानस्य कृतफलोपकारकत्ववत् अध्यापनफलोपकारकत्वस्य उपपत्त्या आत्मनेपदश्रुतेः अवलम्बनत्वोपपत्तेः। किञ्च आत्मनेपदश्रुत्यैव अध्ययनाङ्गत्वम् उपनयनस्य सिद्ध्यति। सम्माननादिति सूत्रेण आत्मनेपदविधानस्य अकर्तृभिप्रायार्थत्वात् आत्मनेपदविधानस्य अकर्तृ अभिप्राय अर्थत्वात् क्रियाफलस्य कर्तृगामितायां नयतेः आत्मनेपदस्य स्वरितङ्गित इत्यादि सूत्रेण एव सिद्धत्वात्। शोभनम् अग्रे पठ्यतां शिवं मणि अग्रे सरलं वर्तते। ननूपनयनस्य प्रत्यङ्गित्वेन उद्दिश्य अध्यापनस्य ननु उपनयनं प्रत्यङ्गित्वेन उद्देश्याध्यापनस्य तत्फलस्यार्चकस्य च कर्तृगतत्वेपि तस्याध्यापनाङ्गतायां उपनयनजन्यसंस्कारस्य जन्यसंस्कारस्य अकर्तृगतत्वाद् आत्मनेपदम् उपपद्यत इति चेन्न। इति चेत् न उपनयनं ननु अत्र शङ्का भवति। उपनयनं प्रत्यङ्गित्वेन उद्देश्यस्य अध्यापनस्य तत्फलस्य आचार्यकस्य कर्तृगतत्वेपि तस्य अध्यापनाङ्गतायां द्वारभूतोपनयनजन्य संस्कारस्य अकर्तृगतत्वाद् आत्मनेपदम् उपपद्यत आचार्यं तम् उपनयीत। अत्र शङ्का भवति। अत्र शङ्का कीदृशी भवति? आत्मनेपदं परस्मैपदम् आचार्यः तम् उपनयीत। आत्मनेपदविधानस्य अकर्तृभिप्रायत्वात् अप्रियार्थत्वात् स्वरितञ्जत इत्यादि सूत्रेण क्रियाफलस्य कर्तृगामितया नयते आत्मनेपदस्य नयते उपनयीत उपनयीत इति नयित इति छन्दसः प्रयोगः क्रियते। रामसलाई महाभागः क्व सन्ति?
स्वामिचरणाः गुरवः इदानीं क्वचित् साक्षात्कारे व्यापृताः सन्ति, तो अच्छा। तत्रैव जी तत्रैव स्वामिचरणाः अद्य विलम्बः भविष्यति। ननु उपनयनं प्रत्यङ्गित्वेन उद्देश्यस्य अध्यापनस्य तत्फलस्य आचार्यकस्य च कर्तृगतत्वेपि तस्य अध्यापनाङ्गतायाम् अध्यापन अङ्ग अङ्ग तस्य अध्यापनाङ्गतायां द्वारोपभूत उपनयनजन्यसंस्कारस्य अकर्तृगतत्वात् आत्मनेपदम् उपपद्यत इति चेत् न यत्प्रधानं फलमुद्दिश्य क्रियारम्भः तस्य कर्तृगतत्वयोरेव पदव्यवस्था प्रकरणविषयत्वात् अतएव वृत्तिकारेण स्वरितञ्जिता इति आदिसूत्रे यस्य कस्यचित् फलस्य कर्तृगामित्वे मात्रेण आत्मनेपदविधाने यजन्ति याजकाः पचन्ति पाचका अत्र आत्मनेपदं स्यात् तत्रापि दक्षिणादेः कर्तृगामित्वादित्याशङ्का निराकरणाय उक्तं क्रियायाः फलं प्रधानभूतं यदर्थमसौ क्रिया आरभ्यत। क्रियायाः फलं प्रधानभूतं यदर्थमसौ क्रिया आरभ्यत। तो चकारेण यथा भिक्षामटगाञ्जानयेत्यनयोः भिक्षाटनमेव प्रधानभूतम् इति हरिणा चोक्तं यस्यार्थस्य प्रसिद्ध्यर्थम् आरभ्यन्ते पचादयः तत्प्रधानं फलं तेषां न लाभादिप्रयोजनम्। अतएव च भट्टवादैः तथा कामो अर्थसंयोगात् इति भट्टवादैः तथा कामो अर्थसंयोगात् तार्तीयाधिकरणे यदि कामयेत वर्षुकः पर्जन्यः स्यादिति नीचैः सदोमिनुयात् उपन्यस्तम् सदोमानं गुणधर्मात् अध्वर्युगामी सदोमानस्य ध्वर्यवत्वात् यदि कामेत नीचैः सदोमिनुयादिति सामानाधिकरण्येन कामस्य सदोमान कर्तृगतत्वावगमात् इति पूर्वपक्षं कृत्वा कर्तृफल क्रियाफलस्य अध्वर्युगतत्वे डुमीय प्रक्षेपण इति धातोः नियत्वेन आत्मनेपदं स्यात् इति परस्मैपदश्रुत्या अध्वर्युव्यापारस्य पारार्थ्यप्रतीतेः यजमानगतम् एव फलम्। स्पष्टम्? यदि कामयेत वर्षुकाः पर्जन्यः स्यादिति नीचैः सदोमिनुयात् यदि कामयेत नीचैः सदोमिनुयादिति समानाधिकरण्येन कामस्य सदोमानकर्तृगतत्वावगमात् पूर्वपक्षं कृत्वा क्रियाफलस्य अध्वर्युगतित्वेति धातोर् आत्मनेपदं स्यादिति परस्मैपदश्रुत्या अध्वर्युव्यापारस्य पारार्थ्यप्रतीतेर् यजमानगतम् एव फलम्। श्रुतिबलात् यदि कामयेत् यजमान इति अध्याहारेण वाक्यबाधोपपत्तेरिति सिद्धान्तितं यद्यत्र उद्देश्यफलस्य कर्तृगामित्वेपि द्वारभूताय संस्कारस्य अकर्तृगामित्वमात्रेण आत्मनेपदं समर्थ्येत तदा अत्रापि वृष्टिफलस्य अध्वर्युगामित्वेपि नीचैः त्वस्य सदोगतत्वमात्रेण परस्मैपदश्रुतिः समर्थिता स्यादिति तया वाक्यबाधो न स्यात्। तस्मात् संस्कारमात्रस्य उद्देश्यफलत्व असंभवात् किमर्थं वयम् उपनयेन संस्कृता इति संस्कारस्य कैमर्थ्यक्य आकांक्षाम् अर्थज्ञानफलकम् अध्ययनमेव तस्योद्देश्यं फलकम् इति युक्तं न तु आचार्यक फलकम् अध्यापनम्। अकर्तृ अभिप्रायार्थ आत्मनेपदश्रुति विरोधात् एतेन तमध्यापयीत इत्यादि शब्द परामृष्टस्य उपनीतस्य
तप्ते पयसि दध्यानयति स वैश्वदेवामिक्षे इत्यत्र इत्यत्र तत्शब्द परामृष्टस्य दध्यानयन संस्कृतस्य पयसो दधि संसर्गात् घनीभाव प्राप्य आमिक्षा पदवाच्य वाच्यताम् उपगतस्य वैश्वदेवयागेन इव अध्यापनेन सम्बन्धावगमात् उपनयनस्य तदङ्गत्वम् इति निरस्तम्। तद्युक्त उक्त उपनयन संस्कार पूर्वकस्य स्वाध्यायो ध्येतव्य इति स्वविधि प्रयुक्तया नित्य प्राप्तस्य नियमोपासित आचार्य मुखात् लब्धाक्षर ग्रहण रूपस्य अर्थज्ञानफलस्य वेदाध्ययनस्य ब्रह्म विचारात् पूर्वभावित्वं युक्तम्। शोभनम्। जी समझ। तो अस्य केवलं श्रीकण्ठभाष्यम् इदानीं पठित्वा समाप्यते। अस्य शिवार्गमणिदीपिका श्वाध्येष्यामः। अथ अष्टवर्षत्वादियुक्त ब्राह्मणादि उपयुक्त उपनयन संस्कार पूर्वकस्य स्वाध्यायो ध्येतव्यः इति स्वविधि प्रयुक्ततया नित्य प्राप्तस्य ये नित्य विधि नित्य प्राप्तस्य नियम विधि नियमोपासित आचार्य मुखात् लब्धाक्षर ग्रहण रूपस्य अर्थज्ञान ये नियमोपासित अनाध्यायाध्ययन इत्यादि व्यावृत्य नियमोपासित आचार्य मुखलब्धाक्षर ग्रहण रूपस्य अर्थज्ञान फलस्य वेदाध्ययनस्य ब्रह्म विचारात् पूर्वभावित्वं युक्तम्। शोभनम्। जी समझ। नियमोपासिताचार्यस्य मुखात् लब्धाक्षर ग्रहणस्य अर्थ अत्र नियमोपासित आचार्य मुख लब्धाक्षर ग्रहण रूपस्य अर्थज्ञान फलस्य अत्र अर्थज्ञान फलम और मुखलब्ध आचार्य मुखात् लब्धाक्षर ग्रहणं किं भवति अध्ययनम् अर्थज्ञानम् अस्य फलं भवति। वेदाध्ययनस्य ब्रह्मविचारात् पूर्वभावित्वं युक्तम्। वेदाध्ययनात् पूर्वभावित्वं कस्य उपनयनस्य धर्मवद ब्रह्मणोऽपि वेदैकसिद्धत्वाद् अनधीत वेदस्य तद्विचारानुपपत्तेः। तो यथा ब्रह्मविचारे अस्माकं भाष्य भगवता लिखितं भाष्यकारेण स्वाध्यायानन्तर्यं तु सामान्यम्। यद्यपि येषु समाधिषु सत्सु ब्रह्म धर्म जिज्ञासायाः पूर्वं ब्रह्म जिज्ञासितुं शक्यः तथापि पूर्वं च पश्चात् च ब्रह्म जिज्ञासितुं शक्यः तथापि स्वाध्यायानन्तर्यं यावत्तु अपरिहार्यम्। तत्कृते उपनयनादि उपनयनम् और गुरु उपसदनम् तत्र गुरु किमासीत् नियम प्राप्त गुरु उपासना ततः केवलाध्ययनानन्तरं ब्रह्मविचार इति चेत् भवतु नाम तादृशम् अध्ययनं तदनन्तरं तु धर्मविचारः तदस्य तस्य तदसिद्धौ सिद्ध्यभावात्। तो उपनयनं विनापि यद्भवति आचार्यैः प्रतिपादितम् अथा तु धर्मजिज्ञासा प्रथमतः उपाध्यायात् अध्ययनानन्तरं धर्मविचार प्राप्तिः इति तर्हि किमनन्तरम् अस्य आरम्भः धर्मविचारानन्तरं तस्य आरम्भः धर्मजिज्ञासायाः। तो तत्र उपाध्यायाद् अध्ययनानन्तरं धर्मविचारः प्राप्तम्। अच्छा अद्य एतावता विरमिष्यामः। ओम नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने।
ओम नमः शिवाय सततम पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थाभवात्। प्रणम्यन्ते स्वामी चरणा। म्हणते स्वामी दैन्यचितम